वेलकम टू ईपीजी पाठशाला प्रोजेक्ट। भवतां सर्वेषां ईपीजी पाठशाला परियोजनायां सुस्वागतं व्याहरामि। अहं वैद्यसुब्रह्मण्याभिधेयः। अहं राष्ट्रीयसंस्कृतसंस्थानस्य वेदव्यासपरिसरे अतिथिप्राध्यापकरूपेण व्याकरणविभागे कार्यरतः अस्मि। इको एनचि इत्यत्र कं विषयम् अधिकृत्य प्रतिपाद्यते इति संक्षेपेण परिचयं ददामि। इको एनचि इति हि सूत्रम्। इग्वर्णस्य स्थाने यन्वर्णाः विधीयन्ते अनेन सूत्रेण। तत्र दीर्घवर्णानां स्थाने यनादेशो न स्यात्, प्रत्याहारे तेषाम् अनन्तर्भावात्। तेषां स्थाने च यनादेशसिद्धये दीक्षितः तद्वाच्यवाच्ये लक्षणाश्रयणं प्रतिपादयति। तर्हि अणुदित् सूत्रस्य किं प्रयोजनमिति चेत्, अणुदित् सूत्रं तु कस्मिन् अर्थे लक्षणा वक्तव्या इति लक्ष्यतावच्छेदकग्रहाय इति कथयति। तेन लक्षणाश्रयणेन इज्ञनोः स्थान्यादेशयोः संख्यायां समत्वाभावात् स्थानेन्तरतमः सूत्रेण स्थानसाम्यमादाय इकस्थाने यनादेशः प्रवर्तते इति च दीक्षितः अभिप्रैति। परन्तु शब्दरत्नकारः अवात्तम् इत्यादि रूपसिद्धये माहेश्वरसूत्रेषु जातिपक्षस्वीकर्तव्यः इति, अतः अत्रापि जातिपक्ष एव स्वीक्रियताम् इति प्रतिपादयति। तस्मिन् च पक्षे इक् यन् पदाभ्यां स्थान्यादेशयोः समसंख्यात्वदर्शनात् तत्र यथासंख्येनैव निर्वाहः सम्भवति, न तु स्थानेन्तरतमः इति सूत्रेण निर्वाहः कार्यः इति च अभिप्रैति। इमान् विषयान् सर्वान् अधिकृत्य अत्र पाठे विश्लेषेण प्रतिपाद्यते मया। इको एनचि इति हि सूत्रम्। इकः यन् अचि इति पदच्छेदः अत्र द्रष्टव्यः। संज्ञा च परिभाषा च विधिर्नियम एव च अतिदेशोऽधिकारश्च सूत्रं षड्विधं स्मृतम् इत्यभ्युक्तोक्तरीत्या इदं सूत्रं विधिसूत्रं भवति। विधिसूत्रे त्रयः अंशाः भवन्ति। ते च उद्देश्यं, विधेयं, निमित्तं च। उद्देश्यं षष्ट्यां विभक्तौ भवति, विधेयं प्रथमा विभक्तौ भवति, निमित्तं सप्तम्याम् अथवा पंचम्यां विभक्तौ भवति। क्वचित् विभक्तिद्वयेपि निमित्तं दृश्यते। इकः इति इक् शब्दस्य षष्ट्यन्तं पदं, यन् इति यण् शब्दस्य प्रथमान्तं पदम्, अचि इति अच् शब्दस्य सप्तम्यन्तं पदम्। इक् इति प्रत्याहारः। तस्मिन् च प्रत्याहारे ईबुरुल् इति एते चत्वारः वर्णाः सन्ति। यन् इति च प्रत्याहारः। तस्मिन् च प्रत्याहारे यावारल इत्येते चत्वारः वर्णाः उपस्थिताः भवन्ति। अच् प्रत्याहारे अ ईबुरुल् एवो अय्यौ इत्येते वर्णाः अन्तर्भूताः वर्तन्ते। षष्ठीस्थाने योगा इति सूत्रसहकारेण इकः इति षष्ट्यन्तात् पदात् इकस्थाने इत्यर्थः लभ्यते। तस्मिन् इति निर्दिष्टे पूर्वस्य इति सूत्रसहकारेण अचि इति सप्तम्यन्तात् पदात् अजव्यवहितपूर्वस्य इत्यर्थः लभ्यते। तथा च इको एनचि इत्यस्मात् सूत्रात् अजव्यवहितपूर्वस्य इकस्थाने यन् भवति इत्यर्थः सम्पद्यते। संहितायाम् इत्यधिकारे इको एनचि इति सूत्रस्य सत्त्वात् यदा संहिता भवति तदा इकः यन् भवति। यण् इति आदेशः। आदेशानां शत्रुस्वभावत्वात् इकम् अपणीय अर्थात् इग्वर्णान् अपणीय तत्स्थाने यन्वर्णाः प्रवर्तन्ते। एकस्मिन् उदाहरणे सूत्रस्य प्रयोजनं पश्यामः। दधि अस्ति इत्यत्र इकारः इग्वर्णः, अकारः अज्वर्णः। अतः इकः इकारस्य स्थाने यकारः यन्वर्णः भवति। इकारस्य इग्वर्णस्य स्थाने यन्वर्णेषु प्राप्तेषु स्थानेन्तरतमः इति सूत्रेण स्थानसाम्यमादाय इकारस्य तालव्यस्य स्थाने तालव्यः यकारः भवति, न तु वा र ल इत्येते अवशिष्टाः त्रयः वर्णाः। तत्र स्थानभेदात् वकारस्य दन्तोष्ठस्थानत्वात् रेपस्य मूर्धन्यात् लकारस्य दन्त्यात् दध्यस्ति इति रूपं च सिद्ध्यति। सुधी उपास्यः इत्यत्रापि अनेन सूत्रेण दीर्घस्य ईकारस्य यकारः यनादेशः भवति शुद्धिपास्यः इति रूपं च सिद्ध्यति। सुधी उपास्यः इत्यत्र दीर्घः ईकारः अस्ति। ईकारस्य दीर्घवर्णस्य
इक् प्रत्याहारे अप्रवेशात् तस्य कथं यनादेशः इति प्रश्नः अत्र समुदेति। तस्य समाधानं ग्रन्थकृता उक्तं प्रत्याहारग्रहणे तद्वाच्यवाच्ये निरूढा लक्षणा दीर्घाजसि च इति ज्ञापकात् ल्वादिभ्यः इति निर्देशाच्च इति। एवं च प्रत्याहारेषु तद्वाच्यवाच्ये निरूढां लक्षणाम् आश्रित्य दीर्घाणां वर्णानाम् इक् प्रत्याहारानन्तर्भूतानां च यनादेशः क्रियते। एवं तर्हि मनसि सद्यः विचिकित्सा समुदेति का नाम तद्वाच्यवाच्ये निरूढा लक्षणा इति तदुच्यते अत्र। अत्र तत्पदेन इक् प्रत्याहारः ग्राह्यः। तद्वाच्यः इग्वाच्यः ईवुरुलु इत्येते वर्णाः। तद्वाच्यस्य वाच्याः तत्सवर्णाः दीर्घवर्णाः। तेषु दीर्घवर्णेषु इक् पदस्य लक्षणा कर्तव्या इत्यर्थः। अर्थात् इक् पदम् अभिधा लक्षणा व्यञ्जना रूपेषु शब्दव्यापारेषु अन्यतमेन लक्षणाख्य शब्दव्यापारेण तत्प्रत्याहारान् अनन्तर्भूतान् दीर्घान् वर्णान् उपस्थापयति बोधयति इत्यर्थः। एवं च इक् पदम् अभिधा शब्दव्यापारेण ईवुरुलु इत्येतेषाम् उपस्थापकं लक्षणाख्य शब्दव्यापारेण ई ऊर् इत्येतेषां वर्णानाम् उपस्थापकं भवति। एवं अन्येषु प्रत्याहारेषु च एतां तद्वाच्यवाच्ये निरूढां लक्षणाम् आश्रित्य प्रत्याहारानन्तर्भूतानां दीर्घप्लुतवर्णानां ग्रहणं भवति इति ज्ञातव्यम्। एवं च सुधी उपास्यः इत्यत्रापि इको यनचि इति सूत्रेण पूर्वोक्त प्रकारेण लक्षणाश्रयनेन दीर्घस्य ईकारस्य यकारादेशः प्रवर्तते भवति च। तथैव दीर्घस्य ऊकारस्य ओष्ठस्थानसाम्यमादाय वकारादेशः प्रवर्तते। दीर्घस्य ऋकारस्य स्थाने मूर्धस्थानसाम्यम पुरस्कृत्य रेफादेशश्च प्रवर्तते। लिकारस्य दीर्घाभावात् तस्य स्थाने दन्तस्थानसाम्यं पुरस्कृत्य लकारादेशो भवति। शुद्ध्युपास्यः मध्वरिः दात्रंशः लाकृतिः इत्यादीनि उदाहरणानि सिद्ध्यन्ति। तद्वाच्यवाच्ये निरूढालक्षणाश्रयणे किं प्रमाणम् इति अत्र उच्यते। अत्र प्रमाणद्वयं दत्तं वर्तते। तत्र प्रथमं प्रमाणमधिकृत्य आदौ पश्यामः। प्रत्याहारेषु तद्वाच्यवाच्ये निरूढालक्षणाश्रयणे ल्वादिभ्यः इति सूत्रनिर्देश एव ज्ञापकं। लु आदिभ्यः इत्यत्र दीर्घ ऊकारस्य यनादेशं कृत्वा पाणिनिः निर्दिदेश। इक् प्रत्याहारे दीर्घस्य ऊकारस्य असत्वात् तस्य स्थाने वकारादेशस्य अप्रसक्त्या ल्वादिभ्यः इति निर्देश एव अनुपपन्नः भवति। तदनुपपन्नः सन् इक् प्रत्याहारे तद्वाच्यवाच्येषु लक्षणाश्रयणं ज्ञापयति। तेन इक् प्रत्याहारेण दीर्घवर्णानां च बोधनात् दीर्घस्य ऊकारस्य च वकारादेश प्रवृत्तौ न किंचित् बाधकमत्र दृश्यते। अतः ल्वादिभ्यः इति निर्देशः उपपद्यते। एवञ्च ल्वादिभ्यः इति निर्देशात् प्रत्याहारेषु तद्वाच्यवाच्ये निरूढालक्षणाश्रयणीया इति एकं प्रमाणं लब्धम्। अथ च द्वितीयं प्रमाणं निरूप्यते अत्र। अथ च द्वितीयं प्रमाणं दीर्घाजसि च इति सूत्रम्। दीर्घाजसि च इति सूत्रमपि प्रत्याहारेषु तद्वाच्यवाच्ये लक्षणायाः आश्रयणे प्रमाणं भवति। तत् कथमिति चेत् उच्यते। दीर्घाजसि च इत्यस्मिन् सूत्रे नादिचि इति सूत्रम् अकस्सवर्णे दीर्घः इत्यस्मात् सूत्रात् दीर्घः इति पदं प्रथमयोः पूर्वसवर्णः इत्यस्मात् सूत्रात् पूर्वसवर्णः इति पदञ्च अनुवर्तते। तथा च दीर्घाजसि च इति सूत्रस्य दीर्घात् जसि इचि च परे न पूर्वसवर्णदीर्घः इत्यर्थः सम्पद्यते। तथा च दीर्घाझसि च इति सूत्रस्य दीर्घात् जसि इचि च परे न पूर्वसवर्णदीर्घः इत्यर्थः सम्पद्यते। प्राप्तिपूर्वको हि निषेधः इति कारणात् पूर्वसवर्णदीर्घस्य प्राप्तिः प्रथमयोः पूर्वसवर्णः इति सूत्रेण वक्तव्या। तस्य च अकः प्रथमाद्वितीययोरचिपरे पूर्वसवर्णदीर्घः एकादेशः स्यादित्यर्थः। तस्मिन् च सूत्रे अकस्सवर्णे दीर्घः इति सूत्रात् अकः इति पदम् अनुवर्तते। तत्र अकः इति प्रत्याहारस्य निर्देशात् तस्मिन् च प्रत्याहारे दीर्घाणां वर्णानाम् असत्वात् दीर्घाजसि इचि वा परे प्रथमयो पूर्वसवर्णः इति सूत्रेण पूर्वसवर्णदीर्घस्य प्रसक्तिरेव नास्ति। तर्हि गौरी अस् इत्यादौ अतिप्रसक्त्यभावात् दोषाभावेन
तत्र पूर्वसवर्णदीर्घवारणाय आरब्धं दीर्घाजसि च इतीदं सूत्रं व्यर्थं भवति। व्यर्थं सत् तत्सामर्थ्यसम्पादनाय प्रत्याहारनिर्देशेषु तद्वाच्यवाच्ये निरूढालक्षणायाः आश्रयणं ज्ञापयति। ज्ञापिते सति प्रथमयोः पूर्वसवर्णः इत्यस्मिन् सूत्रे अनुवृत्ते अक् प्रत्याहारे च तद्वाच्यवाच्ये लक्षणाम् आश्रित्य दीर्घाणां वर्णानां बोधनात् दीर्घादपि जसि इचि च परे पूर्वसवर्णदीर्घः प्राप्तः। गौरी अस् इत्यादि लक्ष्येषु दोषश्च प्रवर्तते। अतः तेषु लक्ष्येषु पूर्वसवर्णदीर्घवारणाय दीर्घाजसि च इति सूत्रारम्भः सार्थकः दृश्यते। एवम् एतत् सूत्रारम्भश्च प्रत्याहारेषु लक्षणाश्रयणे प्रमाणम्। तथा च इकोयनचि इत्यादिषु सूत्रेषु प्रत्याहारेण लक्षणाश्रयणेन तत्सवर्णानां बोधनेन तेषां च तत्सूत्रविहितकार्याणि सिद्ध्यन्ति। इत ऊर्ध्वं लक्षणायाः आश्रयणे अणुदित्सूत्रस्य किं प्रयोजनम् इति विचारमधिकृत्य पश्यामः। प्रत्याहारेषु दीर्घप्लुतवर्णानां बोधनाय यदि लक्षणा आश्रियेत तर्हि अणुदित्सवर्णस्य च प्रत्ययः इति इदं सूत्रं निष्प्रयोजनं स्यात्। यतः अभिधीयमानानाम् अण्वर्णानां स्वसवर्णबोधकत्वं प्रतिपाद्यते अणुदित्सवर्णस्य च प्रत्ययः इति सूत्रेण। तेन विधेयकोट्यप्रविष्टैः प्रत्याहारैः स्वसवर्णानां दीर्घप्लुतवर्णानां बोधसम्भवात् तत्समानफलप्रतिपादिकायाः लक्षणायाः आश्रयणे अविधीयमानानाम् अण्वर्णानां स्वसवर्णग्रहणबोधकथनस्य अनावश्यकत्वात् अणुदित्सूत्रे अण्पदं निष्प्रयोजनं स्यात् इति चेत् न। अस्याम् अवस्थायां प्रत्याहारेषु लक्षणाश्रयणे अणुदित्सूत्रे अण्ग्रहणं न सवर्णग्रहणबोधनाय अविधीयमानानाम् अण्वर्णानां स्वसवर्णग्रहणबोधकथनस्य अनावश्यकत्वात् अणुदित्सूत्रे अण्पदं निष्प्रयोजनं स्यात् इति चेत् न। अस्याम् अवस्थायां प्रत्याहारेषु लक्षणाश्रयणे अणुदित्सूत्रे अण्ग्रहणं न सवर्णग्रहणबोधकाय अपितु प्रत्याहाराणां कुत्र लक्षणा कर्तव्या इति बोधनाय तत्सूत्रम् अपेक्षितम्। अर्थात् लक्ष्यतावच्छेदकग्रहाय अणुदित्सूत्रे अण्ग्रहणं भवति। एवञ्च प्रत्याहारेषु लक्षणाश्रयणेपि अणुदित्सूत्रे अण्ग्रहणं निष्प्रयोजनं न इत्यर्थः आयाति। तथा च प्रत्याहारेषु अनन्तर्भूतानां दीर्घप्लुतानां वर्णानां बोधनाय अणुदित्सूत्रसहकारेण लक्ष्यतावच्छेदकग्रहपूर्वकतया लक्षणा श्रीयते। तेन दीर्घप्लुतानां तत्तत्कार्याणि सिद्ध्यन्ति इति दीक्षितस्य अभिप्रायः। अत्र शब्दरत्नकारस्तु अस्मिन् लक्षणाश्रयणरूपे विषये विप्रतिपद्यते। अवात्ताम् इति लक्ष्यसिद्धये अक्षरसमाम्नाये जातिपक्षस्य अवश्यम् आश्रयणीयत्वात् अवश्यम् आश्रयणीय जातिपक्षद्वारैव शुद्ध्युपास्यः इत्यादौ दीर्घवर्णस्य तत्तत्कार्यप्रसक्त्या नवा लक्षणाश्रयण आवश्यकता नवा अणुदित्सूत्रे अण्ग्रहणावश्यकता तदेतत् सर्वमग्रे स्पष्टं निरूप्यते अत्र प्रबन्धे। तद्धि शब्दरत्ने आदौ व्यक्तिपक्षे लक्षणायाः आवश्यकत्वं व्यवस्थापितं। तत्र लक्ष्यतावच्छेदकग्रहाय अणुदित्सूत्रे अण्ग्रहणं च आवश्यकम् इति च उक्तम्। उच्चारितः शब्द एव अर्थप्रत्यायकः न तु अनुच्चारितः इति। अणुदित्सूत्रे भाष्ये उक्तत्वात् इक्पदे उच्चारिते सति तत्र संज्ञायाम् इकारस्य उच्चारणात् तेन इकारेण उच्चारितेन स्वसवर्णानां ग्रहणे प्रसक्तेपि इक्पदोपस्थाप्यैः उकारादिभिः स्वसवर्णानां ग्रहणं न स्यात् तेषां तत्र अनुच्चारणात्। अतः उकारादिभिः दीर्घाणां वर्णानां बोधनाय लक्षणा आश्रयणीया। एवं सति लक्ष्यतावच्छेदकग्रहाय अणुदित्सूत्रे अण्ग्रहणम् आवश्यकम्। न केवलं प्रत्याहारेषु लक्षणाश्रयणीया अपितु अस्य चौ इत्यादावपि लक्षणाम् आश्रित्य दीर्घप्लुतानां वर्णानां बोधो भवति। तेन मालीकरोति इत्यत्र दीर्घस्य आकारस्य स्थाने ईकारादेशः सिद्ध्यति। अस्य चौ इति सूत्रे उपात्तः अकारस्तु प्रत्याहारवाच्यत्वेन अभिज्ञातुं न शक्यः। तत्र प्रत्याहारवाच्योऽयम् अकारः इति अभिज्ञाजननाय न किञ्चित् तत्र लिङ्गमस्ति। अतः तत्रापि लक्षणा आश्रयणीया। अतः प्रत्याहारेषु इत्येतत् उपलक्षणम् इत्युक्तम्।
परन्तु शब्दरत्नकारः जातिपक्षमवलम्ब्य लक्षणायाः आश्रयणं दूषयति शब्दरत्ने। वसधातोः लुङि अडागमे प्रथमपुरुषद्विवचनविवक्षायां लुङः तसादेशे तसः तस्तस्थमिपां तां तं तामः इति सूत्रेण तामादेशे अवस् ताम् इति स्थिते च्लिलुङि इति सूत्रेण लुङं निमित्तीकृत्य च्लि प्रत्यये कृते चले सिच् इति सूत्रेण च्लि प्रत्ययस्य स्थाने सिजादेशे च कृते अवस् स ताम् इति जाते सिचि वृद्धिः परस्मैपदेषु इति सूत्रेण वृद्धौ च कृतायाम् अवास् स ताम् इति जाते सस्यार्धधातुके इति सूत्रेण वसः सकारस्य तकारादेशे अवात् स ताम् इति जाते झलो झलि इति सूत्रेण झलः तकारात् परस्य सिचः सकारस्य तकारे झलिपरे लोपे कृते अवात्ताम् इति रूपं सम्पद्यते। परन्तु इदं रूपम् अक्षरसमाम्नाये जातिपक्षाश्रयणं विना नैव सेत्स्यति। कथमिति चेत् उच्यते झलः परस्य सस्य झलिपरे लोपः विधीयते झलो झलि इति सूत्रेण। अतः अवात् स ताम् इत्यत्र अन्यतरस्य तकारस्य झल्त्वेन ग्रहणे अपरस्य तकारस्य झल्त्वेन ग्रहणं दुरुपपन्नं व्यक्तिपक्षे। झल् प्रत्याहारे एकस्यैव तकारस्य सत्वात् एवं च एकः चकारः एकः तकारः झल्त्वेन परिज्ञातुं शक्यः, अपरः तकारस्तावत् झल्त्वेन परिज्ञातुम् अशक्यः भवति। तेन कारणेन तत्र लक्ष्ये अन्यतरः तकारः झल् प्रत्याहारान्तर्भूतत्वेन प्रतिज्ञातुं शक्यः, अपरस्तु न शक्यः। अतः अवात् स ताम् इत्यत्र सकारस्य सिचः सकारस्य लोपः दुर्लभः भवति। अतः तत्र लक्ष्ये सकारलोपसम्पादनाय जातिपक्षः माहेश्वरसूत्रेषु आश्रयणीयः वर्तते। आश्रिते तु माहेश्वरसूत्रेषु एवं च माहेश्वरसूत्रेषु जातिपक्षाश्रयणे प्रत्येकेन वर्णेन तत्तज्जात्याक्रान्तवर्णस्य उपस्थितिर्भवति। तेन कारणेन तकारेण तकारत्वजात्याक्रान्त सकलतकाराणाम् उपस्थितिर्भवति। तेन समेषां तकाराणां झल्त्वेन ग्रहणं संभवति। एवं सति अवात् स ताम् इत्यत्र उभयोरपि तकारयोः तकारत्वजात्याक्रान्तत्वात् तथैव झल्त्वेन ग्रहणं च संभवति तस्य। तेन झलो झलि इति सूत्रेण सकारस्य लोपः भवति, अवात्ताम् इति रूपं च सिद्ध्यति। अतः जातिपक्षाश्रयणे अत्र अभीष्टं रूपं सिद्ध्यति इति जातिपक्षाश्रयणं साधकमेव। एवं च अवात्ताम् इत्यादीनां रूपसिद्धये माहेश्वरसूत्रेषु जातिपक्षः अत्यन्तम् अवश्यम् आश्रयणीयः वर्तते। एवमेव इक् प्रत्याहारोपस्थाप्यैः इकारादिभिः तत्तज्जात्याक्रान्तवर्णानां बोधनात् दीर्घप्लुतेषु वर्णेषु च तत्तज्जातेः सत्वात् दीर्घप्लुतानां वर्णानां च बोधः प्रत्याहारेण सुकरः भवति। तथा च सुधी उपास्यः इत्यादावपि दीर्घवर्णस्य यनादेशः सूपपन्नः भवति। अवात्ताम् इत्यादि रूपसिद्धये अन्व्यतिरिक्त प्रत्याहारस्थले जातिपक्षाश्रयणमस्तु, अन्प्रत्याहारबोध्यवर्णेषु लक्षणाश्रयणमस्तु इत्याक्षेपः यदि स्यात् तदयुक्तम्। अर्धजरतीयस्य अनौचित्यात् अन्प्रत्याहार व्यतिरिक्त प्रत्याहारेषु जातिपक्षाश्रयणम् अन्प्रत्याहारबोध्य प्रत्याहार विषयेषु लक्षणाश्रयणम् इति अर्धजरतीय न्यायस्य अनौचित्यात्। अतः सर्वत्र जातिपक्ष एव आश्रीयते। तद्वारा अवात्ताम् इत्यत्र सलोपः शुद्धिपास्यः इत्यादौ दीर्घस्य वर्णस्य यनाद्यादेशः, अस्य चौ इत्यत्र च दीर्घस्य वर्णस्य उपस्थित्या दीर्घस्य आकारस्य ईकारादेश इति प्रयोजनानि सर्वाणि सिद्ध्यन्ति। जातिपक्षमाश्रित्य अणुदित् सूत्रे अन्ग्रहणं च प्रत्याख्यातं वर्तते भाष्यकारेण। एवं च माहेश्वरसूत्रेषु जातिपक्षावलम्बात् प्रत्याहारेषु तेनैव निर्वाहात् न तत्र लक्षणाश्रयणस्य आवश्यकता वर्तते। किंच अणुदित् सूत्रे अन्ग्रहणं च न कर्तव्यम् इति
प्रयोजनाधिक्यं वर्तते इति शब्दरत्नकारः भाष्याभिप्रायं प्रकटयति। पुनः अत्र इको यनचि इत्यस्मिन् सूत्रे इकस्थाने यनादेशः स्थानसाम्यमादाय स्थानेन्तरतमः इति सूत्रसहकारेण कृतः। अत्र कोऽर्थः स्थानेन्तरतमः इति सूत्रस्य? यत्र एकस्य स्थानिनः स्थाने अनेके आदेशाः प्रवर्तन्ते तस्य स्थानिनः स्थाने सदृशतमः आदेशः कर्तव्यः इति कथयति। तत्रैव यत्र अनेकविधमान्तर्यं तत्र स्थानतान्तर्यं बलीयः इति अन्तरतमः इत्यत्र तमग्रहणेन नानाविधसाम्यं बोधितं। तेषु नानाविधसाम्येषु स्थानसाम्यम् एव बलवत् इति च बोधितं। प्रकृते स्थान्यादेशयोः समसंख्याकत्वात् यथासंख्यम् इकस्थाने यनादेशस्य प्रवृत्तेः सूपपादत्वात् यथासंख्यम् आदेशविधानं परित्यज्य किमर्थं स्थानसाम्यमादाय इकस्थाने यनादेशः विहितः इति अमुं विचारमधिकृत्य अत्र प्रस्तूयते। तद्धि इको यनचि इति सूत्रेण इग्वर्णानां स्थाने यनादेशः विधीयते इति विदितमेव। पूर्वोक्तवत् लक्षणाश्रयणेन इक्प्रत्याहारघटकैः वर्णैः स्वस्वसवर्णवर्णानाम् उपस्थितौ इकारस्य अष्टादशानां भेदानाम् उपस्थितौ उकारस्य अष्टादशानां भेदानाम् उपस्थितौ ऋकारस्य च अष्टादशानां भेदानाम् उपस्थितौ लकारस्य द्वादशानां भेदानां च उपस्थितौ इक्पदेन षट्षष्टिः वर्णाः उपस्थाप्यन्ते इत्यायाति। यन्पदेन सप्तवर्णाः उपस्थाप्यन्ते। यावाला एते वर्णाः अनुनासिक निरनुनासिक भेदेन द्विधा भिद्यन्ते इति कारणात् यावाला इत्येतैः वर्णैः षड्वर्णानाम् उपस्थापनं भवति। तेन यन्पदेन सप्तानां वर्णानाम् उपस्थितिर्भवति रेफस्य एकस्यैव वर्णस्य बोधनात्। तथा च यन्पदेन सप्तवर्णाः गृह्यन्ते। अस्याम् अवस्थायां स्थान्यादेशयोः समसंख्याकत्वाभावात् यथासंख्यमनुदेशः समानाम् इति सूत्रेण यथासंख्यम् अर्थात् क्रमशः स्थानिनस्थाने आदेशस्य विनियोगः दुर्लभः भवति। अतः स्थानेन्तरतमः इति सूत्रसहकारेण स्थान्यादेशयोः स्थानसाम्यं पुरस्कृत्य इग्वर्णानां स्थाने यन्वर्णानां विनियोगः भवति। किञ्च यन्पदेन चतुर्णां वर्णानामेव उपस्थितिः न तु सप्तानां वर्णानां। यनः विधीयमानत्वात् विधीयमानातिरिक्तेषु प्रत्याहारेषु एव अनुदित सूत्रेण लक्ष्यतावच्छेदकग्रहसम्भवात् विधीयमानस्य यनः अनुनासिक निरनुनासिक भेदेन तत्सवर्णानां सत्त्वेपि तत्र लक्षणाश्रयणस्य दुरुपपादत्वेन तेन यन्पदेन चतुर्णामेव उपस्थितिः न तु सप्तानाम् इति चेत् तदानीमपि स्थान्यादेशयोः समसंख्याकत्वाभावात् यथासंख्यसूत्रप्रवृत्त्या न निर्वाहः भवति। अथवा गुणाः अभेदकाः इति परिभाषया वा यन्पदेन सप्तानां वर्णानाम् उपस्थितिः वक्तव्या। आहत्य अत्र सूत्रे स्थान्यादेशयोः समसंख्याकत्वाभावात् स्थानिनस्थाने आदेशस्य यथासंख्येन विनियोग असंभवात् तत्र स्थानसाम्यमादाय इकारस्य स्थाने यकारः उकारस्य स्थाने वकारः ऋकारस्य स्थाने रेपः लकारस्य स्थाने लकारः इति ताल्वोष्टमूर्धधन्तस्थानसाम्यमादाय प्रवर्तते इति दीक्षितः अभिप्रैति। शब्दरत्रकारः पुनः अस्मिन् च विषये विप्रतिपद्यते। यतः पूर्वम् अवात्तां शुद्ध्युपास्यः मालीकरोति इत्यादीनां लक्ष्याणां सिद्धये जातिपक्षाश्रयणस्य व्यवस्थापितत्वात् इक्पदेन इत्वोत्वर्त्वल्त्व जातीनाम् उपस्थितिः भवति। एवं यन्पदेन यत्ववत्वरत्वलत्व जातीनाम् उपस्थितिः भवति। तेन अस्यामवस्थायां स्थान्यादेशयोः समसंख्याकत्वात् तत्र यथासंख्यमनुदेशः समानाम् इति सूत्रसहकारेण क्रमशः स्थानिनस्थाने आदेशाः अत्र प्रवर्तेरन्। यदि व्यक्तिपक्षः स्वीक्रियते तदा इक्पदेन षट्षष्टिः गृह्यन्ते यन्पदेन सप्त गृह्यन्ते इति तत्र पक्षे स्थान्यादेशयोः संख्यायां समत्वं न स्थान्यादेशयोः संख्यायां समत्वं न दृश्यते। तदानीं स्थानेन्तरतमः इति सूत्रेण स्थानिनस्थाने आदेशानां विनियोगः इति उपायोऽयं व्यक्तिपक्षे इति मन्तव्यम्। किञ्च व्यक्तिपक्षे ऋणवर्णयोर्मितः सावर्ण्यं वाच्यमिति वार्तिकेन ऋणवर्णयोः सावर्ण्यबोधनात् ताभ्यां ऋकारलकाराभ्यां त्रिंशतः उपस्थितौ लकारस्य स्थाने रेपस्य प्रवृत्तिः
ऋकारस्य स्थाने लकारस्य प्रवृत्तिश्च स्यादिति अपरोपि दोषः वर्तते। अतः तदानीमपि लक्षणया लक्ष्यार्थबोधात् पूर्ववर्तिनं शक्यार्थबोधमादाय इज्ञनोः स्थान्यादेशयोः समसंख्याकत्वाभावात् दोषस्य तादवस्थ्यात् व्यक्तिपक्षे स्थानसाम्येनैव निर्वाहः भवति। परन्तु सिद्धान्तस्तु जातिपक्षस्य अवश्यम् आश्रयणीयत्वात् तत्पक्षे स्थान्यादेशयोः समसंख्यायां वर्तमानत्वात् तत्र क्रमशः एव स्थानिनस्थाने आदेशाः प्रवर्तेरन्। एवं च जातिपक्षम् अवलम्ब्य यथासंख्यमनुदेशस्समानाम् इति सूत्रेण यथासंख्येन आदेशस्य प्रवृत्तिः वक्तव्या इको एनचि इत्यत्र, न तु लक्षणाश्रयणेन तद्वारा तद्दोषपरिहाराय पुनः स्थानसाम्यम् आदाय आदेशस्य प्रवृत्तिः वक्तव्या इति अत्र विचारः कृतः वर्तते।